ं श्रीमहादेवे नमः श्रीदेवीमाहात्म्यपारायणविधि श्रीपरमेश्वर उवाच गजाननमहं वन्दे गजासुरदिबर्हणं सिद्धिबुद्धियुतं देवं भक्तविघ्नभयापहं महाकाळी महालक्ष्मी महावाणी धिया स्मृता सा पादु महादुर्गा समस्तापन्निवारिणी नवाङ्गं वा त्रयाङ्गं वा जपित्वा च नवाक्षरीं ततो जप्त्वा रात्रिसूक्तं दुर्गा सप्तशदीं पठेद् केवलं पाठमात्रे तु तान्त्रिकं सूक्तमुच्यते होमाङ्गपाठे होमे च वैदिकं तु प्रयोजयेत् अत्र सूक्तं पठेदादौ मध्ये सप्तशती प्रान्ते तु पठनीयं वै देवी सूक्तम् इति क्रमः एका वृत्तावशक्तस्य कङ्गालीति त्रिभिर्दिनैः तदशक्तपठ पठेदेवं देवं पाठोऽयं विप्रकारतः चण्डीपाठफलं देवी शृणुष्व मम सङ्कल्प्य पूजां सम्पूज्य नस्यां न्यस्याङ्गेषु मनुं सकृत् एकावृत्यादि पाठानां प्रत्यहं पठतां नृणाम् एकावृत्या द्विरावृत्या विनश्यति उपसर्गोपशान्त्यर्थं त्रिरावृत्तं पठेन्नरः गृह दोषोपशान्त्यर्थं पञ्चावृतं वरानने महाभये समुत्पन्ने सप्तावृत्तमुदीरयेत् नवावृत्या भवेत् शान्ति मुच्येत् प्राणार्तिजाद्भयाद् राजवश्याय हूत्यै च रुद्रावृत्तम् उदीरयेत् अर्कावृत्या वैरिनाशस्वेष्ट सिद्धिश्च जायते मन्वावृत्या रिपुर्वश्या तथा स्त्रीवश्यदामियात् सौख्यं पञ्चदशावृत्या महदीं श्रियमाप्नुयात् कलावृत्या पुत्रपौत्रधनधान्यसमर्थया राजभीतिविनाशाय शत्रोरुच्चाडनाय च कुर्या सप्तदशावृतं तथाष्टादशकम् प्रिये महारणविमोक्षाय विंशावृत्तं पठे नरः पञ्चविंशावर्धना च भवेद्बन्धविमोक्षणम् अष्टाविंशदिवारेण चाष्टदारिद्र्यनाशनम् अष्टैश्वर्यसमृद्धिश्च षट्त्रिंश द्वारपाठतः सङ्कटे समनुप्राप्ते दुश्चिकित्साभये सदा से कुलच्छेदे चायुषो नाश आगते वैरिवृद्धौ व्याधिवृद्धौ धननाशे तथाक्षये तथैव त्रिविधोत्पाटे महापादेऽधिपादके कुर्यात्सदावृत्तं ततः सम्पद्यते शुभम् विबदस्तस्य नश्यन्ति वृद्धिमायान्ति सम्पदः राजवृत्तिश्च सदावृत्या ततो यादिः परां गतिं मनसा चिन्तितं देवी सिद्धेदष्टोत्तराशदाद् शताश्वमेधयज्ञानां फलमाप्नोति सुव्रते सहस्रावर्तना लक्ष्मी आवृणोति स्वयं स्थिरा प्राप्तो मनोगतान् कामान् नरो मोक्षमवाप्नुयात् यथाश्वमेधः देवानां च यथा हरिः स्तवानामपि सर्वेषां तथा सप्तशदी स्तवः अथवा बहुनोक्तेन किमन्येन वरानने चण्ड्याशदावृत्तिपाठात् सर्वा सिद्ध्यन्ति सिद्धयः इति श्रीवाराहीतन्द्रे देवीमाहात्म्यपारायणविधिः ॐ श्रीमहादेव्ये नमः